नमो भगवते वासुदेवाय। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। गुरवे सर्वलोकानां विषजे भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः। जन्माद्यस्य यतोऽन्वयातितरदच्चार्तेष्वभिघ्नस्वराट् तेने ब्रह्महृदायादिकवये मुह्यन्ति यत्सूरयः। तेजो वारिमृदां यदा विनिमयो यत्र सर्गो मृषा दाम्ना स्वेन सदा निरस्तकुहकं सत्यं वरं धीमहि। धर्मप्रोञ्चितकैतवोऽत्र परमो निर्मत्सराणां सदा वेद्यं वास्तवमत्र वस्तु शिवदं तापत्रयोन्मूलनम्। श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सद्यो हृद्यवरुद्धतेऽत्र कृतिभिः शुश्रूभिस्तत्क्षणात्। निगमकल्पतरोर्गलितं फलं शुकमुखादमृतद्रवसंयुधं पिबत भागवतं रसमालयं मुहुरगो रसिका भुवि भावुकाः। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। यं प्रव्रजन्तमनुपेतमपेतकृत्यं द्वैपायनो विरहकादर आजुहाव पुत्रेति तन्मयतया तरवोऽभिनेदु तं सर्वभूतहृदयं मुनिमानतोऽस्मि। यस्वानुभावमखिल श्रुतिसागमेघ अध्यात्मगद्दीपततितीर्षदां तमोन्दं संसारिणां करुणयाः पुराणगुह्यं तं व्याससूनुमुपयामि गुरुं मुनीनां। मूगं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवं। यं ब्रह्मा वरुणेन्द्ररुद्रमरुद स्तुन्वन्ति दिव्यैस्तवैः वेदैः साङ्गपदक्रमोपनिषदैः गायन्ति यं सामगाः। ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनो यस्यान्तं न विदुःसुरासुरगणा देवाय तस्मै नमः। कोमलं कूजयन् वेणुं श्यामलोऽयं कुमारकः वेदवेद्यं परं ब्रह्म भासदाम्बुरदो मम। भूतैर्महद्भिर्या इमा पुरो विभुः निर्माय शेते यदमूषु पूरुषः भुङ्क्ते गुणान् षोडश षोडशात्मकः सोऽलङ्कृशिष्ट भगवान् भजांसि मे। सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेतवे तापत्रय विनाशाय श्रीकृष्णाय वयं नुमः। श्रीहरे नमः श्रीहरे नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। दशकम् अध्यायम् 22। अध द्वाविंशतितमोऽध्यायः। मैत्रेय उवाच एवमाविष्कृताशेष गुणः कर्मोदयो मुनम् सव्रीड इवं तं सम्राट् उपारदमुवाचः। मनुरुवाच ब्रह्मासृजत् स्वमुखतो युष्मानात्मपरीक्षया छन्दोमयस्तपो विद्या योगयुक्तानलम्बडान् तत्राणायासृजच्छास्मान् स्कन्दोकः सह स्राट्सहस्रपात् हृदयं तस्य हि ब्रह्मा क्षत्रमङ्गं प्रचक्षते अधो ह्यन्योन्यमात्मानं ब्रह्मक्षत्रं च रक्षदः रक्षति स्माव्ययो देव स यः सदसदात्मकः तव दर्शनादेव छिन्ना मे सर्वसंशयाः यत्स्वयं भगवान् प्रीत्या धर्मरागरिरक्षिषोः दिष्ट्या मे भगवान् दृष्टो दुर्दर्शो यो कृतात्मनां दिष्ट्या पादरजस्पृष्टं शीर्ष्णामय मे भवदः शिवं दिष्ट्या त्वयानुशिष्टोऽहं कृतश्चानुग्रहो महान् अपावृतैः कर्णरन्ध्रैः जुष्टादिष्ट्योषधीर्गिरः स भवान् दुहितृस्नेह परिक्लिष्टात्मनो मम श्रोतुमर्हसि दीनस्य श्रापितं कृपया मुने प्रियव्रतोत्थानपदो स्वसेयं दुहिता मम अन्विच्छति पदिं युक्तं वयशीलगुणादिभिः यदा तुद्भवदशील श्रुतरूपवयो गुणान् अशृण्वो नारदादेश त्वय्यासीत् कृतनिश्चया तत्प्रतीच द्विजाग्रेम्यां श्रद्धयोपहृदा मया सर्वात्मनानुरूपां ते गृहमेधिषु कर्मसु उद्यतस्य हि कामस्य प्रतिपादो न शस्यते
अभिनिर्मुक्तसङ्गस्य कामरक्तस्य किं पुनः य उद्यतमनादृत्य कीनाशमभियाचते क्षीयते तद्यशत् स्वीदं मानश्चावज्ञया हतः अहं त्वाश्रणवं विद्वन् विवाहार्थं समुद्यतम् अधस्त्वमुपकुर्वाणः प्रत्तां प्रतिगृहाण मे ऋषिरुवाच बाणमुद्वोढुकामोहम् अप्रत्ता च तवात्मजाम् आवयोरनुरूपोऽसा वाद्यो वैवाहिको विधिः कामः स भूया नरदेवतेत्याः पुत्र्या समाम्नाय विधौ प्रतीतः क एव ते तनयां नाद्रियेत स्वयैव कान्त्या क्षिपतीमिव श्रियं यां हर्म्य पृष्ठे क्वणदं कृशोभां विक्रीडितं कन्दुविह्वलाक्षिं विश्वावनुर्ज्ञपतत् स्वदित्मानां द्विलोक्य सम्मोह विमूढचेताकां तां प्रार्थयन्तीं ललनाललाम् असेवित स्त्रीचरणैरदृष्टां वत्सा मनोरुचपदस्वसारं को नानुमन्येद बुधोऽभियादाम् अधो भजिष्ये समयेन साध्वीं यावतेजो बिभृद्यादात्मनो मे अधो धर्मान् पारमहंस्य मुख्यान् शुक्लप्रोक्तान् बहुमन्ये विहिंस्रान् यदो भवद्विष्यमिदं विचित्रं संस्थास्यते यत्र च भवातिष्ठते प्रजापतीनां पतिरेष मह्यं परं प्रमाणं भगवाननन्दः मैत्रेय उवाच स उग्रद्धन्वन्नियदेवा बभाषे आसीत् तूष्णीमरविन्दनाभं धियोपगृह्णन् स्मितशोभितेन मुखेन चेदो लुलुबे देवहूत्याः सोऽनुज्ञात्वा व्यवसितं महिष्या दुहितु स्फुटं तस्मै गुणगणाढ्याय ददौ तुल्यां प्रकर्षितः शतरूपा महाराज्ञी पारिबर्मान् महाधनान् दम्पत्योपरि यदात् प्रीत्या भुषावासः परिच्छदान् प्रत्तां दुहितरं सम्राट् सदृक्षाय गदव्यतः उपगुह्य च बाहुभ्याम् औत्कण्ठ्योन्महिताशयः अक्ष्रक्नो वंस्तद्विरहं मुञ्जन् बाष्पकलां मुहुः आसिञ्जदं भवत्सेदि नेत्रोदैर्दुहितुशिखाः आमन्त्रतं मुनिवरम् अनुज्ञातः सहानुगः प्रदस्ते रथमारुह्य सभार्य स्वपुरं नृपः उभयो ऋषिकुल्याय सरस्वत्या सुरोधसोः ऋषीणामुपशान्तानां पश्यन्नाश्रमसम्पदः तमायान्तमभिप्रेत्य ब्रह्मावर्तात् प्रजापतिं गीतः संस्तुतिवादित्रैः प्रत्युदीयु प्रहर्षिताः बर्हिष्वमिति नाम पूरी सर्वसम्पत्समन्विता न्यपदन्यत्र रोमाणि यज्ञस्याङ्गं विदुन्वतः कुशाकाशास्त एवासन् शश्वद्धरितवर्चसः ऋषयो यै पराभाव्य यज्ञघ्नान् यज्ञमीजिरे कुशकाशमयं बर्हि आस्तीर्य भगवान् मनुः अजयद्यज्ञपुरुषं लब्ध्वा स्थानं यदो भुवं बर्हिष्मदीं नाम विभूर्यां निर्विश्य समावसद तस्यां प्रविष्टो भवनं तावत्रय विनाशनम् सभार्यः स प्रजाकामान् बुभुषेण्या विरोधदः सङ्गीयमानस्तत्कीर्ते सस्त्रीभिः सुरगायकैः प्रत्युषेष्वनुबद्धेन हृदा गृह्णन् शृण्वन् हरे कदाः निष्णादं योगमायासु मुनिं स्वायम्भुवं मनुः यदा भ्रंशयितुं भावभोगा नश्यो गुर्भगवत्परम् अयादयामास्तस्यासन् यामा स्वान्दरयापनाः शृण्वदो ध्यायदो विष्णोः कुर्वदो ब्रुवदः कदाः स एवं सान्त्वरं निन्ये युगानामेकसप्ततिं वासुदेवप्रसङ्गेन परिभूतगतित्रयः शारीरा मानसा दिव्या वैयासे ये च मानुषाका भौतिकाश्च कथं क्लेशा बाधन्ते हरिसंश्रयं यः पृष्टो मुनिभिप्राक धर्मानानाविधान् शुभान् नृणां वर्णाश्रमाणां च सर्वभूतहितः सदा एतत्त आदिराजस्य मनोचरितमद्भुतं वर्णितं वर्णनीयस्य तदपत्योदयं शृणु इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे द्वाविंशतितमोऽध्यायः श्रीहरे नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द।